अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अथ दक्षिणकोरियादेशस्य राष्ट्रपतेः ली जे म्यूङ्ग् इत्येतस्य मध्ये द्विपक्षस्तरीयः संवादः अद्य वाणिज्य निवेश प्रविधि रक्षा सहयोगादि विषयेषु द्वयोः मध्ये सम्भाव्यमाना अस्ति चर्चा। पश्चिम बंगाल राज्ये नितिन नवीन जेपी नड्डा इत्येतौ निर्वाचनाभियानक्रमे जनसभा मार्गीय प्रदर्शनार्थं सज्जौ। अपरत्र ममता बनर्जी इत्येतस्याः अपि अनारतं प्रचारक्रमः प्रवर्तमानः। तमिलनाडुराज्ये तावत् चन्द्रबाबू नायडू इत्यसौ एनडीए इत्येतदर्थं स्यात् प्रचाररतः। स्टालिन् इत्यस्य अपि चेन्नईनगरे मार्गीय प्रदर्शनम् अद्य। भारत संयुक्त राज्य अमेरिका देशयोः मध्ये वाणिज्यिक सहयोग विषयम् आश्रित्य भवेत् पुनरपि संवादः। मुख्य संवाद साधकानां मध्ये वाशिंग्टन इत्यत्र दिनत्रयं यावत् भवेत् विचारमन्थनम्। उपराष्ट्रपतेः सीपी राधाकृष्णन् वर्यस्य श्रीलंका यात्रा कारणात् द्वयोः देशयोः मध्यगतः सम्बन्धः इतोपि भद्रः जायमानः। भारतेन तावत् विदेशेषु निवसद्भ्यः जनेभ्यः भारतीय नागरिकता प्रदानपरायां योजनायां विहितं शैथिल्यं। मत्स्योपजीविनां कारागारमुक्त्यर्थं प्रकटितः जातः धन्यवादभावः अपि। अथ डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यविशेषः। संयुक्तराज्य अमेरिकादेशेन ईरानदेशस्य वस्तुवाहकजलपोतः अस्ति निगृहीतः। तावत् द्वितीयशान्तिवार्तायाः पूर्वं प्रवृद्धः संघर्षः शान्तिवार्तायां न सम्मिलितः स्यात् ईरानदेशः। साम्प्रतं वार्ताः विस्तृतीकृताः। दक्षिणकोरियादेशस्य राष्ट्रपतिः ली जे म्यूङ्ग् इत्यसौ स्वभार्यया नाम स्वदेशस्य प्रथममहिलया किम हे क्यङ्ग् इत्येतया मन्त्रिभिः वरिष्ठाधिकारिभिः व्यावसायिकप्रमुखैः च संयुतेन उच्चस्तरीयप्रतिनिधिमण्डलेन सह भारतस्य राजकीययात्रायाम् अस्ति। असौ स्वयात्रावधौ प्रधानमन्त्री मोदिना सह पोतनिर्माणव्यापारनिवेश जनसम्बन्ध सांस्कृतिकविनिमयादिकं समेत्य विभिन्नक्षेत्रेषु द्विपक्षस्तरीय सहयोग सुदृढीकरणादिषु अनेक विशिष्टविषयेषु चर्चां कुर्यात्। उभौ नेतारौ पारस्परिकहितस्य क्षेत्रीय वैश्विकप्रकरणेषु अपि विमर्शं कुर्याताम्। अतः प्राक् तस्य राष्ट्रपतिभवने औपचारिकं स्वागतं भवेत्। ततः असौ राजघट्टे महात्मगान्धी इत्यस्मै श्रद्धा सुमनांसि अर्पयेत्। ततः परं प्रधानमन्त्रिणा सह द्विपक्षस्तरीयवार्ताक्रमः अथ उभयोः नेत्रोः मध्ये सहमतिपत्रविनिमयः संयुक्तसञ्चारवार्ता नियताः सन्ति। एतदनु राष्ट्रपतिः ली इत्यसौ भारतमण्डपे वाणिज्यिकसङ्गोष्ठ्यां सम्मिलितः भवेत्। सहैव राष्ट्रपतिः ली इत्यसौ राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अपि सम्मिलेत्। तावत् विदेशमन्त्री डॉक्टर एस जयशंकर इत्यसौ ह्यः नवदिल्ल्यां दक्षिणकोरियादेशस्य राष्ट्रपतिं ली इत्येतं मिलितवान्। विदेशमन्त्रिणा विभिन्नक्षेत्रेषु द्विपक्षस्तरीयसम्बन्धान् इतोपि गभीरान् कर्तुं दक्षिणकोरियादेशस्य राष्ट्रपतेः प्रतिबद्धता प्रशस्ता। विदेशमन्त्रिणा एषः विश्वासः अपि अभिव्यक्तः यत् दक्षिणकोरियादेशस्य राष्ट्रपतेः प्रधानमन्त्री नरेन्द्रमोदिना सह भविष्यमाणवार्ता उभयोः देशयोः विशेषरणनीतिकसन्धिम् इतोपि दृढं कुर्यात्। पश्चिमबंगालराज्ये निर्वाचनाभियानं प्रवर्तमानमस्ति। तत्र राज्ये प्रथमचरणस्य मतदानम् एप्रिल् मासिके 23 दिनाङ्के नियतमस्ति। एतदर्थं भाजपा इत्येतेन दलेन प्रचाराभियानं युद्धस्तरे विधीयमानमस्ति। तावत् राज्ये ह्यः प्रधानमन्त्री मोदिनः बांकुरा, पुरुलिया, झारग्राम, पश्चिम मेदिनीपुर स्थानेषु चतस्रः जनसभाः अभवन्। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबंगालराज्यस्य झारग्रामनगरे निर्वाचनसम्बद्धां जनसभां सम्बोधितवान्। तेन तत्र उक्तं यत् राज्ये एकतः भाजपा इति दलं रिक्थं संरक्षितुं समीहते, अपरतः टीएमसी इति दलं सीमालङ्घकेभ्यः प्रशासनं विधातुं प्रयतते।
एतस्मिन् प्रचाराभियानक्रमे प्रधानमन्त्री पुरुलिया जनपदे अपि निर्वाचनसम्बद्धां जनसभां सम्बोधितवान्। तत्र तेन अभिहितं यत् जनोत्साहवीक्षणात् परम् एतत् स्पष्टं यत् भाजपा एतत् दलं बहुमतम् अवाप्य राज्ये प्रशासनसङ्घटनाय सिद्धप्रायमस्ति इति। इस बार बीजेपी बहुत भारी बहुमत से सरकार बनाने जा रही। और जब मैं भारी बहुमत से कह रहा हूं, मतलब कि पक्के विश्वास से कह रहा हूं, इस बार सरकार भारी बहुमत से बीजेपी की सरकार बनने वाली है। प्रधानमंत्री उक्तवान् यत् देशे यदा जनाः भयभ्रष्टाचाराभ्याम् आतङ्किताः जायन्ते तदा सुशासनाय भाजपा एतत् दलमेव चिन्वन्ति ते। त्रिपुराम् आरभ्य असमराज्यं यावत् एतदेव अभवत्। जहां भी भय और भ्रष्टाचार चरम पर पहुंच जाता है, वहां लोग बीजेपी पर भरोसा करते हैं, बीजेपी को चुनते हैं। और यही आज हम बंगाल में होते देख रहे हैं। बंगाल के लोगों ने भी ठान लिया है, भय आउट, भरोसा इन। प्रधानमंत्री ततः पश्चिमबंगालराज्यस्यैव बांकुराजनपदस्थिते विष्णुपुरनगरे अपि विजयसङ्कल्पसभां समबोधयत्। तत्र प्रधानमन्त्री अवदत् यत् भाजपा इत्येतस्य दलस्य लक्ष्यं विकसितभारते पुत्रीणां भूमिकायाः विस्तृतिः अस्ति इति। असौ अकथयत् यत् किन्तु संविधानस्य कण्ठनिरोधकं सीमालङ्घकेभ्यः संरक्षणदात्री टीएमसी इति दलं महिलाभ्यः अधिकारं न दातुमिच्छति। अत एव टीएमसी अथ कांग्रेस इत्येताभ्यां दलाभ्यां सम्मिल्य षड्यन्त्रस्य महिलाधिकारहरणस्य च कार्यम् अचिरादेव संसदि विहितम् इति। प्रधानमंत्री विश्वासम् अभिव्यक्तवान् यत् मे मासिके चतुर्थे दिनाङ्के आगम्यमानः निर्वाचनपरिणामः भाजपा इत्येतस्य दलस्य पक्षे भवेत्। तदनुसारेण तदा पश्चिमबङ्गालराज्यात् भ्रष्टाचारः स्वतन्त्रं समुन्मूलितः भवेत्। केन्द्रस्य कल्याणकारी योजनाः राज्ये सर्वथा प्रयुक्ताः भवेयुः, अथ च दुराचारिणः कारागारे भवेयुः। प्रधानमंत्री नरेंद्र मोदी व्यस्ते निर्वाचनपरे कार्यक्रमे अपि पश्चिमबङ्गालराज्यस्य प्रसिद्धस्य झालमुरी इति भोज्यपदार्थस्य आनन्दं गृह्णन् आलक्षितः। प्रधानमन्त्रिणा तावत् एतत् विशिष्टं क्षणं सामाजिके सञ्चारपटले एक्स इत्यत्र अपि समुपस्थापितम्। पश्चिमबङ्गालराज्ये नितिन नवीन जेपी नड्डा इत्येतौ निर्वाचनाभियानक्रमे जनसभामार्गीयप्रदर्शनार्थं सर्वथा सज्जौ। अपरत्र ममता बनर्जी इत्येतस्याः अपि अनारतं प्रचारक्रमः प्रवर्तमानः एव। तावत् तमिलनाडुराज्ये चन्द्रबाबू नायडू इत्यसौ एनडीए इत्येतदर्थं प्रचाररतः अद्य भवेत्। स्टालिन् इत्यस्य अपि चेन्नईनगरे एव तावत् मार्गीयप्रदर्शनम् अद्य भविष्यति। केन्द्रीय गृहमंत्री अमित शाह तमिलनाडु राज्यस्य ईरोड जनपदस्य मोदक्कुरिचि विधानसभा क्षेत्रे ह्यः मार्गीय प्रदर्शनं विहितवान्। एतस्मिन् अवसरे असौ डीएमके इत्येतस्य दलस्य प्रशासनं तीव्रतरवाचा प्रहरन् भ्रष्टाचारे तदेयां संलिप्तिं प्रतिपादितवान्। तत्र असौ उक्तवान् यत् इह एआईएडीएमके इत्येतद्दलं सम्मिल्य एडप्पादी पलानिस्वामी इत्यस्य नेतृत्वे वयम् एनडीए इत्येतस्याः दलगतायाः संयुतेः प्रशासनं विधातुं विश्वसीमः। गृहमन्त्री तमिलनाडुराज्यस्य जनेभ्यः स वचनमुक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदिनः नेतृत्वे पुनः एकदा तमिलनाडुराज्याय तदीयं विलुप्तं गौरवं वयं प्रत्यर्पितुं सिद्धाः। तेन स्थानीयजनाः साग्रहम् अभ्यर्थिताः यत् ते तमिलनाडु विधानसभानिर्वाचने एनडीए इत्येतस्यै संयुतये समर्थनं कुर्युः इति। के साथ मिलकर एडप्पाडी जी के नेतृत्व में
हम एनडीए की सरकार बनाने का विश्वास रखते हैं। एआईएडीएमके बीजेपी सरकार होने के साथ ही तमिलनाडु में डीएमके का भ्रष्टाचार का शासन समाप्त हो जाएगा। तमिलनाडु की कानून और व्यवस्था की स्थिति हम सभी राज्यों की तरह अच्छी करेंगे और नरेंद्र मोदी जी के नेतृत्व में फिर से एक बार तमिलनाडु को अपना खोया हुआ गौरव वापिस दिलाने का हमारा संकल्प है। विधानसभा निर्वाचनात् प्राक् प्रवर्तन निदेशालयस्य निकायैः ह्यः पश्चिमबङ्गालराज्ये अनेकस्थानेषु सहसान्वीक्षणं विहितम्। एतस्मिन् क्रमे प्रवर्तन निदेशालयेन सन एंटरप्राइज इत्यस्य प्रबन्धननिदेशकः जॉय कामदार इत्यसौ बेहाला इति उपनगरस्य ज्योतिष रॉय इति मार्गस्थितात् तदीयादेव आवासात् निगडितः। अथ एतेन बल्लीगंज स्थितस्य कोलकातारक्षिणाम् उपायुक्तस्य शान्तनुसिन्हा बिस्वास इत्यस्य आवासे अपि सहसान्वीक्षणं विहितम्। लब्धसूचनानुसारम् एतत् प्रकरणं कथित अवैधघटनाक्रमाणां वित्तप्रवाहस्य च निरीक्षणसम्बद्धमस्ति। एवं तत्र राज्ये पृथक् पृथक् स्थानत्रये सहसान्वीक्षणं सम्पन्नं। त्रिषु च स्थानद्वयं शान्तनुसिन्हा बिस्वास इत्येतेन सम्बद्धम् अस्ति। अथ मुख्यमन्त्रिपदासीनायाः ममता बनर्जी इत्यस्याः वस्तुतः एषः विशिष्य सम्बद्धः अपि मन्यते। ऐषमः बेंगलुरु टेक् समिट इत्येतस्मात् समायोजनात् पूर्वं राजधान्यां ताज पैलेस इत्यत्र सद्यः एव ओपन डायलॉग इत्येतद् आयोजितम् अभवत्, यत्र प्रविध्योद्योगस्य बहवः प्रमुखाः एकत्र मञ्चे समागताः। IT, डीप टेक, सेमीकंडक्टर, इलेक्ट्रिक मोबिलिटी इत्येतेषां क्षेत्राणां नेतृत्वकर्तारः नवोद्यमसम्बद्धाः अथ निवेशकाः च तत्र भागम् अगृह्णन्। ज्ञातव्यमस्ति यत् ऐषमः नवंबर मासे बेंगलुरुनगरे आयोक्ष्यमाणे सम्मेलने 75तः अधिकदेशाः 1800तः अधिकाः प्रदर्शकाः, 1,000तः अधिकाः नवोद्यमसंस्थाः अथ 60,000तः अधिकाः आगन्तुकाः च भागं ग्रहीष्यन्ति इति अपेक्षमाणमस्ति। सम्मेलनार्थम् एतस्य वर्षस्य विषयः AI एंड बियॉन्ड इति अस्ति। सॉफ्टवेयर टेक्नोलॉजी पार्क्स ऑफ इंडिया इत्यपि अस्मिन् सम्मेलने सहयोगं प्रयच्छति। STPI इत्यस्य महानिदेशकः अरविंद कुमारः तावत् एतद् आयोजनं प्रविधिपरेभ्यः संस्थानेभ्यः अत्यन्तं माहात्म्यं धत्ते इति निरूपितवान्। भारत संयुक्त राज्य अमेरिका देशयोः मध्ये वाणिज्यिक सहयोग विषयमाश्रित्य पुनरपि संवादः भवेत्। मुख्य संवाद साधकानां मध्ये वाशिंग्टन इत्यत्र वस्तुतः दिनत्रयं यावत् विचारमन्थनं भवेत् इति ज्ञातव्यं तथ्यम्। उपराष्ट्रपतिः CP राधाकृष्णन् वर्यस्य श्रीलंका यात्रा कारणात् द्वयोः देशयोः मध्यगतः सम्बन्धः इतोपि भद्रः जायमानः अस्ति। भारतेन विदेशेषु निवसद्भ्यः जनेभ्यः भारतीय नागरिकता प्रदानपरायां योजनायां शैथिल्यमपि विहितमस्ति। अथ मत्स्योपजीविनां कारागारमुक्त्यर्थं भारतपक्षतः धन्यवादभावः अपि प्रकटितः जातः। डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यविशेषः समक्षमायातः अस्ति। तावत् संयुक्तराज्य अमेरिका देशेन ईरान देशस्य वस्तुवाहकजलपोतः हस्ते निगृहीतः इति तावत् तस्य वक्तव्यस्य साररूपः। तावत् द्वितीय शान्तिवार्तायाः पूर्वं प्रवृद्धः संघर्षः शान्तिवार्तायाम् ईरान देशः कथमपि न सम्मिलितः स्यात् इति सूच्यमानमस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।